ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तः मनाः पार्थ योऽयञ्युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। न्यायतेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिरापो नलो वायुः खां मनो बुद्धिरेव च अहङ्कारं निधीयं मे भिन्ना प्रकृतिरष्टधा अपरेयं नितस्त्वन्यां प्रकीर्तिर्विद्धि मे परां जीवभूतां महाबाहो ययेदन्धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मतः परन्तरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पुरुषं नृषु पुण्यो गन्धः पृथिवीयां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्ता ये वेति तान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येष गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायानेतां तरन्ति ते न मां दुष्कृतनो मूढाः प्रपद्यन्ते नराधमाः मायया पार्थ ज्ञानाः असुरं भावमाश्रिताः चतुर्विधा व्रजन्ते मां ज्ञानासुकृतिनोऽर्जुना आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानित्वात्मैव मे मतम् आस्थितः सा हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वसुदेवः सर्वमिति सा माहात्मसु दुर्लभः
कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्त्येन देवताः नियममाष्ठाय प्रकृत्या नियता स्वया यो यय्यन्तनुं भक्ताः श्रद्धायार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभन्ते च तथा कामान् मया इव विहितान् हितान् तन्वातु तन् अतन् अन्तवत्तु फलं तेषां तद्भावत्यपमेधशां देवान् देवजयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमां पन्न मन्यते माम बुद्धयाः परं भावम् अजानन्तः मामाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगामाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वा मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं ज्ञानां पुण्यकर्मणां ते द्वन्द्वा मोहनिर्मुक्ताः भजन्ते नाम दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मत विदुः कृत्स्नम् यदात्मा कर्म चाखिलम् साधिभूतादि दैवं मां सदि यज्ञां च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अभिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नित्यतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूता भावोद्भावकरः विसर्गः कर्म संज्ञिताः अभिभूताङ्कक्षरो भावः पुरुषश्चाधिदैवतम् अभियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्ता कलेवरं यः प्रयति समद्भावं यति न्यास्त्र संशयः
ययौ वापि स्मरन् भावं त्यज्यन्त्यन्ते कलेवरम् तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यार्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन ते च चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति प्रार्थानुचिन्तयन् कविं पुराणामनुशासितारां तारम् अनीयां समनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदाक्षरौ विदो वदन्ति विश्नन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचार्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वाद्वाराणि संयम्य मनोहृत्ति निरुन्ध्य च मूर्धिन्याद्यात्यमानाः प्राणम् आस्थित योगधारणाम् ॐ इत्येकाक्षरं ब्रह्म व्याहारन् माम् अनुस्मरन् यः प्रयाति त्यजन् देहं सा याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्या पुनर्जन्म दुःखालयम शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मः भुवना लोकाः पुनरावर्तितोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्तां ते होरात्रौ विदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्रिर्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूताग्रामः स एव मे भूत्वा प्रलीयते रात्रियागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अवक्त्योऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमां मम पुरुषः
परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् तत्र काले आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः सन्मास उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनः धूमो रात्रिस्तथा कृष्णः सन्मासा दक्षिणायनम् तत्र चान्द्रमासं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकायायत्य नावृत्तिम् अन्यया वर्तते पुनः नैन्ते स्त्री पार्थ ज्ञानयोगी मुह्यति नैते स्त्री पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मो योगो नाम अष्टमोऽध्यायः अथ ॐ श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगो नाम श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविज्ञा राजगुह्यं पवित्रम् इदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धाधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमानि वर्तन्ते मृत्युसंसारवर्त्मनि माया ततम् इदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चां तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूताभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ वृषजाम्यहम् प्रकृतिं स्वाम् अवस्थाप्य विसृजामि पुनः पुनः भूताग्रामम् इमं कृत्स्नम् अवक्षं प्रकृतिर्वशात् न च मां तानि कर्माणि निबध्नाति धनञ्जय उदासीनम् असक्तं तेषु कर्मसु मायाध्यक्षेण प्रकृतिः सूयते च चराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते
अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम् अपरं परं भावम् अजन्तो अजानन्तः मां भूतः महेश्वरम् मोगा मोगाशामोगकर्माणः मोगज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिमोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यन्यन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं क्रियतायन्तो मां यन्ततश्चादृढावृताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन प्रकृत्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञः स्वदाहम् अहमौषधम् मन्त्रोऽहमहमेवैज्यम् अहमेवाज्यम् अहम् अग्निरहं हुतम् पीताहम् अस्य जगतः माता दाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षीः निवासः शरणं सुहृत् प्रभावः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहम् वर्षं निग्राहं युसृजामि च अमृतं चैव मृत्युश्च सदा सच्चाहमर्जुन त्रैविद्यमां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गगतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नान्ति दिव्यान् दिवि देवलो भोगान् ते तं भुक्त्वा सर्वविलोकौ विशालम् क्षीणे पुण्ये लोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्ये अन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि माम् अवकौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानं भोक्ता च प्रभुरेव च न तु माम् विजानन्ति तत्त्वेनास्नाताश्च्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या उपहृतम् अश्नामि प्रयतात्मनः यत्करोसि यदानासि यजुहोसि ददासि यत्तपस्यासि कौन्तेय तत्कुरुस्व मदर्पणम् शुभाशुभं फलैरेवं मोक्षसे कर्मबन्धनैः
सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेतु दुराचारः भजन्ते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वच्छातिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त्यः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणाः पुण्याः भक्ता राजस्यस्तथा अनित्यम् असुखल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भावमद्भक्तः मद्याजी मन्नमस्कुरु मामे वैष्यसि युक्त्वैनम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः।